व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति अमुक्पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति अमुक्पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य एतस्य तृतीयपादस्य पूर्णता अपि भविष्यति। अद्य पंचसूत्राणि व्याख्यानार्थम् अंगीकृतानि वर्तन्ते। तानि सन्ति अवेक्षणे कन्, लुब मनुष्ये, जीविकार्थे चापण्ये, समासाच्च तद्विषयात्, अभिजित विदभृत्, छालावत्, शिखावत्, शमीवदूर्णवत्, श्रूम दणो यय। एतानि सूत्राणि सन्ति। एतेषां क्रमशः व्याख्यानं भवति। पूर्वं काशिकारीत्या अनन्तरं भाष्यदृष्ट्या विचारः क्रियते। अवैक्षणे कन् इति सूत्रविषये अत्र काशिकाकारः इति सूत्रं व्याख्याति। तत्र पूर्वम् अवेक्षण इत्यस्य किं तात्पर्यं तद्विषये वक्ति। अवक्षिप्यते येन तत् अवेक्षणं। कर्णे ल्युड् प्रत्ययः वर्तते। तत्र अवेक्षणे वर्तमानात् प्रातिपदिकात् अत्र कन् प्रत्ययः भवति। यदा अत्र प्रयोगः वर्तते व्याकरणकेन नाम त्वं गर्वितः, तो अत्र व्याकरणेन नाम त्वं गर्वितः, अत्र यः अत्र अर्थः अत्र स्वीकृतः वर्तते अवेक्षण रूपः। तस्मिन् अवेक्षणे अर्थे वर्तमानात् व्याकरण प्रातिपदिकात् अत्र कन् प्रत्ययः तेन व्याकरणे व्याकरणकम् इति भवति। व्याकरणकेन नाम त्वं गर्वितः इत्युक्ते अत्र किमस्ति, वस्तुतः सम्यक्तया व्याकरणं नाधीतवान्, किन्तु आत्मानम् अधिकं वैयाकरणं मन्यते इति कृत्वा अत्र तस्य विषये अत्र कथनं वर्तते। अवक्षेपणम् अत्र निन्दा इति ज्ञायते। अत्र हरदत्तः कथयति अवक्षेपः निन्दा। अवक्षेपणं नापि येन जनाः निन्द्यन्ते तत् वर्तते अवक्षेपणम्। अत्र यद्यपि व्याकरणं स्वतः अवेक्षणं न करोति, अपि तु वेदाङ्गत्वात् तस्य प्रशंसनं भवति। तथापि यस्य तथा भूतः कश्चन अभिमानः वर्तते, तदा सः तस्य विषये अयं प्रयोगः वर्तते। व्याकरणे नाम त्वं गर्वितः, व्याकरणविषयम् आदाय त्वं गर्वितः वर्तते। तथापि यस्य तद अवलेपम् अवाहवति तस्य अवेक्षणं भवत्येव। एवमेव याज्ञिकां नाम आम्नायः यः वर्तते सोऽपि याज्ञिकः कथ्यते। तस्मिन् विषये अत्र याज्ञिक्यम् इति नूने कल्पसूत्रं गृह्यते। तो याज्ञिक्येन नाम त्वं गर्वितः अर्थात् कल्पसूत्रं पठित्वा भवान् गर्वितः वर्तते इति कृते प्रयोगः वर्तते। तो परस्य कुत्सार्थं यद उपादीयते तत् इदाह उदाहरणम्। यत्र परस्य अन्यस्य कस्यचित्
कुत्सार्थम यद उपादीयते, कुत्सार्थम निंदार्थम यद उपादीयते, तत्र व्याकरणक शब्दः याज्ञिक्यक शब्दः एते तथैव उदाहरणत्वेन अत्र शब्दः स्वीकृतः। यत् पुनः स्वयमेव कुत्सितं तत्कृते अत्र अनेन सूत्रेण कार्यं न भवति। तत्र कुत्सिते इति सूत्रं वर्तते, तेन कन् प्रत्ययः यथा कुत्सितः देवदत्तः कुत्सितकः, कुत्सितः यज्ञदत्तः कुत्सितकः इति भवति। अत्रैव प्राग्वीयस्य अवधि अत्र पूर्णा जाता, यतोहि इतः अनन्तरम् अत्र अन्यत् सूत्रं वर्तते काशिका ग्रन्थे इवे प्रतिकृतौ, तद्विषये अत्र एतत् चिन्तनं वर्तते। भाष्यकारः अत्र अवेक्षणे कन् इति सूत्रविषये किं प्रतिपादयति तावत् वयं पश्यामः। भाष्यकारः कथयति अवेक्षणे कन् विधीयते कुत्सिते कः। यद्यपि अवेक्षणमपि कुत्सनं भवति, किन्तु अत्र तत्र कुत्सितः इत्यर्थः कृतः वर्तते कुत्सिते इति सूत्रेण। अत्र कुत्सितः अर्थः प्रातिपदिकेन गम्यते, यद्यपि तत्रापि प्रातिपदिकेन गम्यते, किन्तु अत्र अवेक्षणं भिन्नं कुत्सितं भिन्नम् अनेन प्रतीयते। अवेक्षणे कन् विधीयते, कुत्सिते कः प्रत्ययः विधीयते। क एतयोः अर्थयोः विशेषः कः। विशेषः अर्थात अवेक्षण कुत्सन इति द्वावपि शब्दौ पर्यायत्वेन गृहीतो वर्तेते, तर्हि तत्र कुत्सित इति शब्दो वा भवेत्, अवेक्षण इति शब्दो वा भवेत्, तेन कश्चन विशेषः अनयोः अर्थयोः वर्तते वा अथवा सामान्य रूपेण वर्तते। उच्यते अत्र वर्तते एकत्र तत्र कुत्सनं करणत्वेन गृहीतं वर्तते, एकत्र कर्मत्वेन गृहीतं वर्तते। अर्थात तस्य साधनं यद् वर्तते तत् निन्दितं वर्तते, अथ च यस्य कर्म यद् वर्तते तन्निन्दितं वर्तते। तो यत्र साधनं निन्दितं तत्र अवेक्षण अर्थः गृह्यते, यत्र कर्म निन्दितं तत्र कुत्सित अर्थः गृह्यते। अवेक्षणे वै कुत्सितं करणं तेन यत् कुत्स्यते तदपि कुत्सितं भवति। अवेक्षणं यद् वर्तते तत् कुत्सितं करणं, कुत्सितस्य करणं भवति। तेन करणेन यत् कुत्स्यते तदपि कुत्सितं भवति इति कृत्वा कुत्सित अर्थस्य विषये प्रयोगः जायते। तत्र कुत्सितम् इत्येव सिद्धं भवति, तत्र कुत्सितम् इत्येव सिद्धं भवति इति एवं रूपेण अत्र भगवान् भाष्यकारः प्रतिपादयति। अत्र कैयटः अपि एतस्य विषये अतीव शोभनतया प्रतिपादयति। यद्यपि कनोः स्वरभेदः तथापि असति अर्थभेदे कुत्सिते कंश्च इत्येव वक्तव्यं, न तु पृथक् योगद्वयं। पृथक् योगकरणात् नूनम् अनयोः अर्थयोः भेदः। यद्यपि अत्र कनोः स्वर भेदः वर्तते तथापि अत्र अर्थभेदे कुत्सिते कंश्च इत्येव वक्तव्यं स्यात्, न तु पृथक् योगद्वयं, पृथक् सूत्रद्वयं करणीयं भवेत्। अत्र पृथक् योगकरणस्य प्रयोजनं किमस्ति, यद् नूनम् अर्थयोः भेदः वर्तते स तु न निश्चीयते इति प्रश्नः वर्तते। अवेक्षणं येन अवक्षिप्यते निन्द्यते तद्वाचितः कन प्रत्ययः अस्तु स्वयं कुत्सिते ततः क प्रत्ययः इति विषय विभागः अत्र वर्तते। अतएव अत्र उक्तम् अवेक्षणं वै कुत्सितं, न हि स्वयं कुत्सितम् अवेक्षणं भवति। स्वयं कुत्सितम् अवेक्षणं न भवति, अवेक्षणस्यापि कुत्सितत्वम् अस्ति इत्यर्थः। एवं रूपेण कैयटः एतस्य व्याख्यानं कृतवान्। तेन ज्ञायते येन साधनेन कुत्स्यति तत् साधनं कुत्सितं वर्तते, तेन स जनः अपि कुत्सितः भवति इति एतस्य तात्पर्यम् अत्र कृतं वर्तते।
भाष्यकारः पुनः अग्रे वक्ति एवं तर्हि यत् परस्य कुत्सार्थम् उपादीयते तत् इह उदाहरणम्। यत् परस्य अर्थात व्याकरणादिकं स्वयं कुत्सितम् अपि आश्रय विशेषे मदम उपाहरत अवेक्षणं परस्य भवति इत्तद्वाचिनः कन् प्रत्ययः भवति इति तत्तात्पर्यं कैयटः कथयति। कैयटः कथयति तात्पर्यं व्याकरणेन नाम अयं गर्वितः, व्याकरणकेन नाम अयं गर्वितः अर्थात व्याकरणं शास्त्रम् अधीत्य तेन गर्वितः भवति, तेन अतएव गर्वधारणमेव तस्य निन्दनं वर्तते। एवं याज्ञिक्य शब्दः कल्पसूत्रवाचकः वर्तते अत्र। तेन याज्ञिक्येन नाम अयं गर्वितः अर्थात तस्य अभिमानम् आवहति इत्यर्थः एव रूपेण सः गर्वितः निन्दितः भवति। यत् स्वकुत्सार्थम् उपादीयते तत्र उदाहरणम् अर्थात यत् कुत्सार्थं स्वयमेव तस्य शब्दस्य उपादानं भवति। यदा कुत्सितः देवदत्तः कुत्सितः यज्ञदत्तः तेन देवदत्तकः कुत्सितकः अत्र कुत्सित इति सूत्रेण कन् प्रत्ययः। तो एवं रूपेण अर्थविभागात् प्रत्ययविभागः इति व्याख्यायते। अग्रे तावत् सूत्रं वर्तते लुम् मनुष्ये। एतस्य विषये काशिकाकारः कथयति एतत् सूत्रं संज्ञायाम् एव प्रवर्तते। कथमिति यतो हि इतः पूर्वं संज्ञायां च इति सूत्रं वर्तते तस्य अत्रापि अनुवृत्तिर्भवति। फलतः संज्ञायां विहितस्य कनः मनुष्ये अभिधेये लुप् भवति। अर्थात संज्ञा विषये यदा यह शब्दः अत्र विरुद्धते यतो संज्ञायां च इति सूत्रेण इव इत्यर्थे कन् प्रत्ययः भवति। तत्र यदा मनुष्यवाची सः शब्दः भवति तत्र यह संज्ञा विषये कन् प्रत्ययः तदा तत्र तस्य कन् प्रत्ययस्य लुक् भवति अनेन सूत्रेण इति तात्पर्यम्। अत्र लुप् भवति अर्थात लुप् इति शब्देन तस्य अदर्शनं भवति। चञ्चा इव मनुष्यः चञ्चा कश्चन मनुष्यः पुरुषः अतीव दुर्बलः कुरूपश्च वर्तते तस्य कृते चञ्चा इव अयं मनुष्यः इति उक्तिः वर्तते। चञ्चा नाम तृणमयः पुमान्, तृणमयः तृणे निर्मितः कश्चन यः पुरुषः कश्चन भवति क्षेत्रे तस्य निर्माणं भवति तत्र पक्षिणां भीति प्रदानार्थं। तत्र चञ्चै विचञ्चा इति एव रूपेण अयं प्रयोगः वर्तते। तत्र चञ्चा इति शब्दात् अत्र कन् प्रत्ययः भवति। तो चञ्चा इव मनुष्यः चञ्चा इति कथनं वर्तते। एवं दासी खरकुटी इत्येव। तो दासी इव वर्तते इति दासी, खरकुटी इव वर्तते इति खरकुटी। अत्र चञ्चा शब्दात् दासी शब्दात् खरकुटी शब्दात् अत्र संज्ञां च इति सूत्रेण कन् प्रत्ययः भवति तस्य लुम् मनुष्य इति सूत्रेण लोपः भवति। मनुष्ये इति किम्? तो मनुष्ये अत्र मनुष्यः नास्ति प्रतिपादितः यत्र तत्र न भवति। यथा अश्व इव अश्वः अश्वकः, उष्ट्र इव उष्ट्रः उष्ट्रकः, गर्दभ इव गर्दभः गर्दभकः। तत्र मनुष्यः अत्र वाच्यत्वेन न वर्तते अपितु तत्र अश्वः उष्ट्रः गर्दभः एव भवति इति कृत्वा संज्ञां च कन् प्रत्ययः भवति तस्य लुक् न जायते। देवपथादेः आकृतिगणत्वात् तस्यैव अयं प्रपञ्चः वेदितव्यः। अग्रे सूत्रम् आयाति यद्यपि भाष्ये एतत् सूत्रं न गृहीतं वर्तते किन्तु अष्टाध्याय्यां काशिकायां च गृहीतं वर्तते देवपथादिभ्यश्च। तो देवपथादि आकृतिगणत्वात् तस्यैव अयं प्रपञ्चः विस्तारः बोधितव्यः वेदितव्यः इति प्रतिपादयति अत्र काशिकाकारः। भाष्यकारः तस्मिन् विषये वदति किमर्थं मनुष्ये लुग् विधीयते न लुगेव उच्येत। अर्थात अत्र मनुष्ये अभिधेये लुप् कथनस्य का आवश्यकता? लुक् एव उच्यताम्। किं लुगा? लुक् इति कथनस्य किं विशिष्टं तात्पर्यं भवति, विशिष्टं प्रयोजनं भवति? किञ्च वर्तते यत् लुगः स्थाने भवान् लुप् इति वदति।
उच्यते। अत्र लिंग सिद्ध्यर्थम लुब् मनुष्ये। लिंग सिद्ध्यर्थम अत्र मनुष्ये अर्थे प्रत्यय से लुप कथ्यते। चंचा विचंचा, बद्रिका बद्रिका, खरकुटी खरकुटी इत्यत्र। तो लिंग सिद्ध्यर्थम मनुष्य लुप विधीयते। किम तात्पर्य लिंग सिद्ध्यर्थम इत्यस्य? अत्र तदेव लिंगम तस्य स्यात्। भिन्नः भिन्नं लिंगं न भवेत्। यथा चंचा इव चंचा इत्येव भवति। अत्र चंचा इति शब्दः स्त्रीलिङ्गात् तदेव लिंगं तस्य भवति। एवं बद्रिका इव बद्रिका, खरकुटी इव खरकुटी तदेव लिंगं भवति। वचनं तु अभिधेय वदे भवति। चंचा चंचे मनुष्यौ इति प्रयोगः जायते। तदुक्तं हरितिक्यादिषु व्यक्तिः। लुकितु मनुष्यवत् लिंग प्रसंगः चेत् अत्र लुक् स्यात्। तर्हि अत्र किं स्यात्? तत्र मनुष्यः यः वर्तते तस्य लिंगं तल्लिंगं साते तस्य तल्लिंगं लुक् इषति तल्लिंगं भवति। अत्र एतस्य विषये अत्र चिन्तनं करणीयम्। यत्र लुकि कृते यथा अयं तत्र ग्रन्थकारः वदति, भाष्यकारः, यत् लिंग सिद्ध्यर्थं मनुष्यो लुक् विधीयते। अत्र लुकितु मनुष्य लिंग प्रसंगः इति कैयटः तस्य व्याख्यानं करोति। अत्र कारणं वर्तते वदामि तावत्। अत्र लुकिषति तत्र तथैव अर्थः भवति। तत्र यतोहि अत्र मनुष्य लुपि प्रतिषेधः इति लिंगस्य विशेषलिंगस्य प्रतिषेधः भवति। मनुष्य लुपि प्रतिषेधः इत्युक्तं वर्तते। अत्र नागेशः एतद् लिखितवान् यत् मनुष्यलुपि प्रतिषेधः भवति। तो मनुष्यलुपि प्रतिषेधस्य सत्त्वात् अत्र न जायते एवं रूपेण अत्र कथयति। तो अत्र मनुष्यलुपि प्रतिषेधः इति अत्र वाक्यं वर्तते, येन लुपि विषये तस्य प्रतिषेधः भवति इति अत्र भाष्यकारः किं नाम तत्र कैयटोपि तथैव व्याख्यातवान्, नागेशोपि व्याख्यातवान्, तथैव हरदत्तोपि लिखति मनुष्य लुपि प्रतिषेधः। तो एतत् तत्र एव रूपेण अत्र प्रतिपादितं वर्तते। अग्रे तावत् सूत्रं वर्तते जीविकार्थे चापण्ये। जीविकार्थे चापण्ये इति सूत्रविषये कैयटः कथयति जीविकार्थं यत् अपण्यं तस्मिन् अभिधेये कनः लुप् भवति। तो जीविकार्थं यत् अपण्यं तस्मिन् अभिधेये कनः लुप् भवति। विक्रियते यत् तत्पण्यं यस्य विक्रयणं भवति तत्पण्यं क्रियते। यच्च अपण्यं भवति तत् जीविकार्थे तत्र विक्रियते यत् तत्पण्यं यन्न विक्रियते तत् अपण्यं। तो जीविकार्थं यत् अपण्यं, जीविकार्थः स्वयमेव आददाति न तु विक्रीणाति, तस्मिन् अधेये कनः लुप् भवति
यथा वासुदेवः शिवः स्कंदः विष्णुः आदित्यः। अत्र वासुदेवः शिवः, तो अत्र शिव वासुदेव इव प्रतिकृतिः इति वासुदेवः, शिव इव प्रतिकृतिः इति शिवः, स्कंद इव प्रतिकृतिः इति स्कंदः, विष्णु इव प्रतिकृतिः इति विष्णुः, आदित्य प्रतिकृतिः अत्र आदित्यः। अत्र एतेषां वासुदेवादि शब्दानाम् अत्र प्रतिकृति विषया जीविकार्थः कृता वर्तते। ततः विहितः यः इवे प्रतिकृतौ इति सूत्रेण खन् प्रत्ययः तस्य लुक् भवति अत्र जीविकार्थे चापणे इति सूत्रम्। तेन वासुदेवः शिवः स्कंदः विष्णुः आदित्यः इत्येव भवति। कथम एतेषां जीविकात्वं जीविकार्थत्वं, तो देवलकादीनां जीविकार्थाः देव प्रतिकृतयः उच्यन्ते। यतो यः अर्चकः भवति सः एताः मूर्तिः अर्चयति, भक्तजनाः तत्रागत्य किञ्चित् अर्पयन्ति, तत्र देव विग्रहे अर्पितं यद्धनं तद्धनं स्वजीविकार्थं स्वीकरोति अर्चकः इति देवलकादीनां जीविकार्थाः देव प्रतिकृतयः भवन्ति इति कथ्यते। अपण्ये इति कम्? हस्तिकान् विक्रीणीते, अत्र हस्तिक शब्दः वर्तते, हस्तिकान् विक्रीणीते, अश्वकान् विक्रीणीते, रथकान् विक्रीणीते। हस्तिनः प्रतिकृतिः इति हस्तिकः, अश्वस्य प्रतिकृतिः इति अश्वकः, रथस्य प्रतिकृतिः इति रथकः। अत्र प्रतिकृतौ अर्थे अत्र तेभ्यः शब्देभ्यः अत्र कन् प्रत्ययः वर्तते। तस्य च कन् प्रत्ययस्य अत्र लुक् न भवति। कथमिति? अपण्य तत्र अपण्य तत्र एते पण्यार्थाः एते सन्ति इति कृत्वा अत्र न भवति। अत्रापि देवपथादेः एतत् सूत्रं विस्तार रूपं वर्तते। एवं रूपेण एतस्य विषयेपि काशिकाकारः व्याख्यात्वान्। भाष्यकारः एतद् विषये कथयति, अपण्ये इत्युच्यते तत्र इदं न सिद्ध्यति शिवः स्कन्दः विशालः। अत्र एतत् सिद्धिः न स्यात्, यतो हि अपण्य विषये भवान् कथयति। तदा भाष्यकारः समाददाति, किं कारणं? मौर्यै हिरण्यार्थिभिः अर्चाः प्रकल्पिताः। अत्र विषये मौर्यैः हिरण्यार्थिभिः अर्चाः प्रकल्पिताः। अत्र एतद् विषये उच्यते मौर्यैः हिरण्यार्थिभिः मौर्यैः अत्र अर्चाः प्रकल्पिताः भवन्ति। भवेत् तासु न स्यात् यास्तु एताः सम्प्रति पूजार्थाः तासु भविष्यति। अर्थात ये मूर्तीनां निर्माणं कुर्वन्ति तेषां कृते विक्रीणन्ति च ये, तेषां कृते अत्र प्रतिमाः शिल्पवन्तः ये भवन्ति ते मौर्याः कथ्यन्ते। ये प्रतिमानां निर्माणं कुर्वन्ति विक्रेतुं ते मौर्याः वर्तन्ते। तो मौर्यैः हिरण्यार्थिभिः द्रव्यार्थिभिः धनार्थिभिः अर्थाः प्रकल्पिताः। तत्र अर्थात् तत्र विक्रेतुम् एताः प्रतिमाः प्रकल्पिताः वर्तन्ते। भवेत् तासु न स्यात्। अतः तासां प्रतिमानां विषये अत्र कन् प्रत्ययस्य विधानो न भवति। यास्त्वेताः सम्प्रति पूजार्थाः, यास्त्वेताः मूर्तयः सम्प्रति पूजार्थाः गृहीताः, तासु तत्र कन् प्रत्ययस्य तत्र लुप् भवति इति वक्तुं शक्यते। तो एवं अत्र एतस्य विषये प्रतिपादनं जातम्। अग्रे तावत् सूत्रं वर्ते समासाच्च तद्विषयात्। समासाच्च तद्विषयात् इति सूत्रविषये अत्र काशिकाकारः वदति यत् तदित्यनेन प्रकृत इव अर्थः निर्दिश्यते तद्विषयात् इत्यत्र तत् इति पदेन।
फलतः इवार्थ विषयात् समासात् अपरस्मिन् इवार्थे एव छः प्रत्ययः भवति। अर्थात इवार्थ विषयात् समासात् अपरस्मिन्, समासात् अपरस्मिन् स्थले, अपरस्मिन् इवार्थे, यह समासार्थः इव वर्तते तद्भिन्न धन इवार्थे वर्तमानं यत् प्रातिपदिकं तस्मात् छ प्रत्ययस्य विधानं भवति। यथा काकतालीयम्, अजा कृपाणीयम्, अन्धकवर्तकीयम्। तो अत्र यह अर्थः प्रदर्शितः वर्तते। इवार्थ विषयात् समासात् अपरस्मिन् इवार्थे इति कथितं वर्तते। तो अत्र तस्मिन् इवार्थे एव छः प्रत्ययः भवति। अत्र एव करणस्य किं तात्पर्यं वर्तते? तो अत्र एव कार्यः वर्तते तत्र पुनः वचन करणार्थम। अतएव अत्र हरदत्तः कथयति एवकारः पौनर्वचनिकः इत्युक्तवान्। अत्र छः प्रत्ययः प्रधानतया प्रकृतेऽपि न परामर्शते, अनेनैव तस्य विधानात्। अत्र समासस्य इति कथनं वर्तते, तो समासस्य तद विषयत्वानुपत्तेः इति तत्र समास कथनं कृतं वर्तते। तेन इवार्थ विषयः इवार्थ विषयात् समासात् परस्मिन् इवार्थे अर्थात भिन्न इवार्थे एव छः प्रत्ययः भवति। यथा काकतालीयं वर्तते, काकतालस्य इव इति काकतालीयम्, अजा कृपाणस्य इव इति अजा कृपाणीयम्, वर्तिकः इव इति अर्धवर्तकीयम्। एवं रूपेण एतस्य विषय अत्र कथितं वर्तते। अतर्कितोपरतं चित्रीकरणम् उच्यते। अतर्कितोपरतं या तर्कितोपरतं नास्ति, तत् चित्रीकरणं कथ्यते। तत् कथं? काकस्य अगनं यादृक्षिकं, यथा काकः कुत्रापि आगतवान्, तो सः काकः अत्र स्वयमेव नागतः, किन्तु यस्मिन् समये सः यदृच्छया आगतः तस्मिन् समये एव तालवृक्षस्य पतनं जातम् अथवा तालफलस्य पतनं जातम्। तो तेन तालेन पततः काकस्य वधः कृतः जातः। तो अत्र एवम् एव काकतालीयम् इति भवति। यदा तात्कालिकं तत्र तस्य आयोजनं विनैव यत्किमपि संघटते तत् काकतालीयं कथ्यते। यस्मिन् समये काकः तालवृक्षस्य अधः आगतवान् तस्मिन् समये एव तत्र तालफलं तत्र पतितं, तेन काकस्य मृत्युः सञ्जाता। अतएव काकतालीयः इति न्यायः अत्र प्रचलितः। एवमेव अजाकृपाणीयम्, यस्मिन् समये तत्र अजायाः गच्छन्त्याः कृपाणेन अधः पतता तदा तस्य बद्ध जाता है। अर्थात कश्चन ऊपरी वर्तते, तस्य हस्तात् कृपाणं पतितं, तस्मिन् समये एव अजायाः गमनं तस्मात् मार्गात् संजातं, तदैव तस्य बधौ अपि संजातः। यद्यपि यस्य हस्तात् कृपाणं तत्र पतितं तः ज्ञात्वा तथा न कृतवान्, तथापि तथा जातम्, अतः अजाकृपाणीयम्। एवं अन्धकवर्तकीयम्, यः कश्चन अन्धकः हस्तौ प्रसारितवान्, तस्य हस्ते काचन वर्तिका आगता, तर्हि यः तत्र एवं नास्ति यः प्रयत्नं विधाय तादृशं संकल्पं विधाय वर्तिकां गृहीतवान्, अपि तु अनायासेन आगता। तो एतेषु विषयेषु अत्र इव विषये अत्र छः प्रत्ययः भवति इत्युक्तं वर्तते। अतर्कितोपनतं चित्रीकरणम् उच्यते।
तत्कथम काकस्य आगमनं यादृच्छिकं तालस्य च पतनं तेन तालेन पतता काकस्य वधा कृता एवमेव देवदत्तस्य तत्रागमनं दस्यूनां चोपनिर्वातः तैश्च तस्य वधः तत्र यो देवदत्तस्य दस्यूनां च समागमः सः काकतर समागम सदृशः इत्येव वक्तुं शक्यते। अतश्च देवदत्तस्य वधः काकताल वध सदृशः इति द्वितीयार्थः समुपद्यते। तत्र प्रथमे समासे द्वितीये प्रत्ययः, प्रथमे समासः भवति द्वितीयत्र प्रत्ययः भवति। समासश्च अयम् अस्मादेव ज्ञापकात्, अस्मादेव ज्ञापकात् तत्र समासः भवति। तो एवं अत्र एतद् विषये उक्तं वर्तते काशिका ग्रन्थे। सकाकतालवध सदृशः द्वितीयः उपमार्थः तत्र प्रथमे समासः द्वितीये प्रत्ययः। समासश्च अयम् अस्मादेव ज्ञापकात् वर्तते, न हि अस्य अपरं लक्षणम् अस्ति। अथवा सुसुपा इति सूत्रेण अत्र समासः क्रियते, तेनमेव एतस्य विषये प्रयोजनम् अत्र दत्तं वर्तते। अत्र एतस्य सूत्रस्य विचारे अत्र कथयति भाष्यकारः, तत् इत्यनेन किं प्रतिनिर्दिश्यते उच्यते छ प्रत्ययस्य प्रतिनिर्देशः भवति। इवार्थः छ प्रकृतः इति कस्य सर्वनाम्ना परामर्शः अत्र उच्यते। अत्र प्रकृतस्य परामर्शः भवति। क पुनः समासः नाम छ विषयः स्यात् उच्यते। इह अत्र एतद् विषये अत्र प्रतिनिर्देशः भवति। किं भवति अत्र इवार्थः छः प्रकृतः कस्य सर्वनाम्ना परामर्शः इति प्रश्नः आचार्यः कथयति। छ इत्यस्य परामर्शः भवति। पुनः तत्र प्रश्नः भवति, कथं पुनः समासः नाम छ विषयः स्यात्, समासः छ विषयः कथं भवितुमर्हेत् उच्यते। एवं तर्हि इवार्थः अत्र कृते इवार्थे भवति। यदि तर्हि समासार्थः अपि इवार्थे प्रत्ययः अपि समासेन उक्तत्वात् प्रत्ययः न प्राप्नोति। कथं तर्हि द्वौ इवार्थौ वर्तेते। अत्र द्वौ इवार्थौ कथं भवतः उच्यते। काकागमनम् इव तालपतनम् इव काकगमनम् इव तालपतनम् इव कालतालं कथ्यते। काकतालमिव कालतालं काकतालीयम् एवं रूपेण विग्रहे सति अत्र छ प्रत्ययः भवति। तेन एतस्य तात्पर्यं जायते। तो एवं एतस्य विषये अग्रे तत्र कैयटः अत्र विचारयति सम्यक्तया। सः कथयति, अने कथं पुनरिति इति प्रतीकमादाय सः कथयति, अनेनैव छस्य विधानात् छ विषयस्य अनुवादात् अनुपत्ति। अनेनैव छ प्रत्ययस्य अर्थात् अनेन सूत्रेणैव छ प्रत्ययस्य विधानात् छ विषयस्य अनुवादानुपत्तिः, छ विषयस्य अनुवादानुपत्तिः स्यात्। अतएव अत्र एवं तर्हि इवार्थः इत्युक्तं वर्तते। तत्र उच्यते एवं तर्हि अर्थः, एवं तर्हि इवार्थः अत्र स्वीक्रियते। अर्थात् प्रधानस्यापि छस्य परामर्शस्य अयुक्तत्वात् गुणभूतस्य इव इवार्थस्य परामर्शः अनेन क्रियते। छेच इति नियम विधाने अस्मादेव ज्ञापकात् इत्यर्थे इवार्थे अत्र समासः केन समासः सुप्सुपा इत्यनेन समासः। यदुक्तं समासेन उक्तत्वात् इत्यस्य किं तात्पर्यं। तो वचन सामर्थ्यात् स्यात् इति चेत् अत्र शस्त्री श्याम इत्यत्रापि प्रसंगः स्यात्। फलतः शस्त्री श्यामादीनां तु अंतर्भूतेव अर्थानाम् उपमेय प्रधानानाम् उपमेयांतरेण संबंधाभावात्
अत्र छस्य छ प्रत्यय से अप्रसंग अर्थात छ प्रत्यय अत्र न स्यात्। यद् भाष्ये काका गमनमिव ताल पतनमिव काकतालीयम् इत्युक्तं वर्तते तस्य कः आशयः। तदा कज्जटः कथयति वृत्ति विषये कालताल शब्दौ काकतैल संवेत क्रियावाचिनो वर्तेते। तत्र काकागमनं देवदत्तागमनस्य उपमानं भवति। एवं तालपतनं दस्यु निपातस्य उपमानं भवति। तालेन तु यः काकस्य वधः स देवदत्तस्य दस्युना वधस्य उपमानम् इति वधादि काकतालीयादि शब्दवाच्याः संपद्यते इत्युक्तम् अत्र काशिकाकारेण क्षमतां कैयटेन। यद्यपि यत्र नागेशस्यापि यत्र विचारः वर्तते, नागेशः तत्र तावत् तत्र काकागमनो देवदत्तागमनस्य उपमानम् इति विषये अत्र कथयति। अत्र पूर्वोत्तरपदयोः काकागमन सदृश तालपतन सदृशयोः लक्षण अत्र भवति। तालपतन काकगमन इत्यादि शब्दे सामान्याधिकरणे तदर्थयोः अत्र अन्वयः भवति एवं रूपेण व्याख्यातवान्। तो इत्थम् एतत् सूत्रस्य व्याख्यानं सम्पन्नम्। अग्रे सूत्रं वर्तते अभिजित् विदवृत् छालावत् शिखावत् शमीवत् ऊर्णावत् एवं अत्र श्रीमदणो यय इत्युक्तं वर्तते। एतस्य तात्पर्यं वयं चिन्तयामः। अत्र यद् प्रतिपादितम् एतस्मिन् श्रुते अभिजित्यादि सूत्रे यत् एवं भूतम् एतत् सूत्रं वर्तते तद्विषये अत्र काशिकाकारः वदति। तत्र किं वदति सः यत् आयुधजीविसंघात् इत्यस्य अत्र निवृत्तिः जायते। तेन अभिजित् प्रभृतिभ्यः अण्णन्तेभ्यः प्रातिपदिकेभ्यः स्वार्थे यय प्रत्ययः भवति। अभिजितः अपत्यम् एवं रूपेण। तो अत्र एतद् विषये अत्र पश्यामः। अत्र कथयति अभिजित् अपत्यम् इत्यण् अनन्तात् तदनन्तरं यय प्रत्ययः भवति। तेन आभिजित्याः आभिजित्यो आभिजिताः वैदभृत्याः वैदभृत्यो वैदभृताः। तो एवं रीत्या अत्र एते प्रयोगाः अत्र कथिताः सन्ति। अत्र गोत्र प्रत्ययस्य अत्र अणः ग्रहणम् इष्यन्ते। आभिजितः मुहूर्तः आभिजितः स्थाली एवं स्थालीपाक इत्यत्र न भवति इत्यत्र चिन्तितम्। अत्र एतस्य विषये अत्र अयं भाष्यकारः किं वक्तवान् पश्यामः। भाष्यकारः कथयति अणः गोत्रात् गोत्रवचनम् अणः गोत्रात् गोत्रग्रहणं करणीयम्। गोत्रवाचकः शब्दात् गोत्रग्रहणं करणीयम्। गोत्रात् इति वक्तव्यम्। इहमाभूत् आभिजितः मुहूर्तः आभिजितः स्थालीपाकः इति वारणार्थम् अत्र प्रयोगस्य धारणं क्रियते। तो अत्र उच्यते गोत्रात् इति वक्तव्यम्। गोत्रवाचिनः अत्र कार्यं भवति। इहमाभूत् आभिजितः मुहूर्तः आभिजितः स्थालीपाकः अत्र न भवेत्। तो एवं रूपेण अत्र तस्य वारणाय अत्र इहमाभूत् अभिजितः मुहूर्तः अस्य अभिजितः इति वक्तुम् अत्र तथा न प्रवर्तते। गोत्रम् इति च तथैव। किन्तु एतस्य विषये अत्र पश्यामः गोत्रमिति च वक्तव्यम्। गोत्रमिति न करणीयं स्यात्। एवं विषये अत्र उच्यते गोत्रमिति च वक्तव्यं। किं प्रयोजनम्? आभिजितिकः इति प्रयोगः सिद्धये।
गोत्राश्रयः भूः यथा स्यात् अविजितः गोत्रापत्यम् आभिजितः इति प्रयोगे अत्र भूय प्रत्ययस्य सिद्धनार्थं यसिद्ध्यर्थम् अत्र एतत् सूत्रं कथितं वर्तते। गोत्रमिति शक्यम् अकर्तुम्, अत्र गोत्रशब्दस्य आवश्यकता अपि नास्ति, गोत्रशब्दस्य प्रयोगोऽपि न करणीयः। कथमिति आभिजितिकः इति प्रयोग कथं स्यात्? तदा उच्यते गोत्रात् अयं स्वार्थिकः प्रत्ययः अत्र वर्तते, स गोत्र एव भवति, गोत्रात् भिन्नं न भवति। एवं रीत्या अत्र एतत् सूत्रमपि व्याख्यातम्। अत्रैव एतस्य पञ्चमाध्यायस्य तृतीयपादस्य पूर्णतापि सिद्धा भवति। तत्र आगामि दिवसात् अत्र पञ्चमाध्यायस्य चतुर्थपादस्य विषये चर्चा भविष्यति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।